प्रकारेण यजमानस्य गोत्रः गोत्रोद्भवस्य अक्षन्तगोत्रोद्भवस्य भरद्वाजनामधेयस्य साई प्रत्यूषानामधेयकुटुम्बस्य वेपालगोत्रोद्भवस्य माधवरावनामधेयस्य कैलजानामधेयस्य प्रहर्षानामधेयकुटुम्बस्य शाण्डिल्य महर्षिगोत्रोद्भवस्य चिन्नभैरवद्धरावनामधेयस्य पार्वतीनामधेयते श्रीकान्तनामधेयस्य अष्टानक्षत्रजातस्य चैतन्यानामधेयस्य महतीनामधेयते कलिमेक्कगोत्रोद्भवस्य चैतन्यानामधेयस्य धात्रे नामदेवते विन्नोल्लगोत्रोद्भवस्य बाबुरजयनामधेयस्य श्रीलतारजयनामधेयस्य श्रीचरन्रजयनामधेयस्य श्रीवैभवरजयनामधेयस्य सह कुटुम्बस्य ऐर्वाकगोत्रोद्भवस्य चन्द्रशेखरजयनामधेयस्य धर्मपत्नी दिव्यानामदेवते अन्वेषरजयनामधेयस्य योचनरजयनामधेयस्य श्रेष्ठारजयनामधेयस्य सूर्यानामदेवतेराकुटुम्बस्य कौण्डिन्यगोत्रोद्भवस्य पाण्डुरङ्गन्नामधेयस्य द्रौपदीज्योतिनामधेयस्य रञ्जितकुमारनामधेयस्य मानसानामधेयस्य दिवांसनामधेयस्य तन्वेशनामधेयस्य राकुटुम्बस्य दोषिल्लगोत्रोद्भवस्य श्रीकान्तनामधेयस्य लतानामधेयस्य तनूजानामधेयस्य भव्यश्रीनामधेयस्य नकुलचौधरीनामधेयस्य द्विजातानामधेयराकुटुम्बस्य मधुनालोत्रोद्भवस्य ऋग्देवरजयनामधेयस्य द्रौपदीरमादेवीनामधेयस्य साईराम प्रमोदनीनामधेयराकुटुम्बस्य रविपालगोत्रोद्भवस्य किशोरकुमारनामधेयस्य विजयलक्ष्मीनामधेयस्य पवनकुमारनामधेयस्य प्रीतिनामधेयस्य नियारावनामधेयस्य नक्षरानामधेयस्य विपर्लगोत्रोद्भवस्य विनीतनामधेयस्य वैष्णवीनामधेयस्य ध्रुवन्नामधेयराकुटुम्बस्य पशुपनोरिगोत्रोद्भवस्य निखिलकृष्णानामधेयस्य कृष्णवेणीनामधेयस्य युक्तनिखिलनामधेयस्य इवन्निखिलनामधेयराकुटुम्बस्य गुप्तनीलगोत्रोद्भवस्य चन्द्रारजयनामधेयस्य राज्यलक्ष्मीनामधेयराकुटुम्बस्य सुदर्शनरजयनामधेयस्य भावनानामधेयस्य हर्षिकारजयनामधेयस्य कैवत्यारजयनामधेयराकुटुम्बस्य पशुपनालोत्रोद्भवस्य श्रीनिवासरजयनामधेयस्य द्रौपदीलक्ष्मीनामधेयस्य निहारिकानामधेयस्य निशान्तरजयनामधेयराकुटुम्बस्य कौण्डिन्यगोत्रोद्भवस्य परशुरामगौडनामधेयस्य द्रौपदीसन्ध्याराणीनामधेयस्य यशवन्तकुमारनामधेयस्य ऋग्वेदनामधेयस्य कौण्डिन्यगोत्रोद्भवस्य भुग्रैलैनामधेयस्य शुक्लानामधेयस्य राजेन्द्रप्रसादनामधेयस्य दीपिकानामधेयस्य कवितानामधेयस्य राकुटुम्बस्य भारद्वाजगोत्रोद्भवस्य गणपतिचिदानन्दस्वामीजीनामधेयस्य धर्मपत्नी श्री दत्तविजयानन्दतीर्थस्वामीजीनामधेयस्य राकुटुम्बस्य जीमवलगोत्रोद्भवस्य सौम्यरजयनामधेयस्य वसन्तानामधेयस्य वीरारजयनामधेयस्य कीर्तिरजयनामधेयस्य दीक्षितारजयनामधेयस्य हर्षितरजनामधेयराकुटुम्बस्य नागेश्वरगोत्रोद्भवस्य अप्पारावनामधेयस्य धननायकनामधेयस्य विजयानामधेयस्य ललितानामधेयस्य रत्नालोनामधेयराकुटुम्बस्य जन्नालोत्रोद्भवस्य सत्यनारायणरजयनामधेयस्य लक्ष्मीनारायणदेवीनामधेयस्य राघवरजनामधेयस्य भाग्यवरजनामधेयराकुटुम्बस्य वेचक्लगोत्रोद्भवस्य हर्षितवेङ्कटरावनामधेयस्य लक्ष्मीशकुन्तलानामधेयस्य एन्बी तेजस्वीनामधेयस्य राकुटुम्बस्य योगेशनामधेयस्य पशुपनोत्रोद्भवस्य चित्तम्मनामधेयराकुटुम्बस्य चापलोत्रोद्भवस्य हरिनारायणरजयनामधेयस्य सुजातानामधेयते विनोदनामधेयस्य अभिजितरजनामधेयस्य मनोरञ्जनरजयनामधेयस्य विजयलक्ष्मीनामधेयस्य राकुटुम्बस्य परिचक्लगोत्रोद्भवस्य बालराजनामधेयस्य रजनीनामधेयस्य भार्गवनामधेयस्य धरणीयोगश्रीनामधेयस्य नरसिंहानामधेयस्य सुलोचनानामधेयस्य बिन्दुतेजस्वीनामधेयस्य लिखितवर्धननामधेयस्य स्वामीनामधेयस्य सरितानामधेयस्य साईकृतिनामधेयस्य श्रीनिवासनामधेयस्य दीपानामधेयस्य कालकायगोत्रोद्भवस्य अर्जुनरजयनामधेयस्य दीपिकानामधेयस्य लावण्यानामधेयस्य प्रार्थीरजयनामधेयस्य कौण्डिन्यगोत्रोद्भवस्य मनन्मनामधेयस्य कृष्णगौरनामधेयस्य पार्थिवगौरनामधेयस्य तनुष्कानामधेयस्य जयदेवगौरनामधेयस्य राकुटुम्बस्य अस्माकं राकुटुम्बानां क्षेमस्थैर्यधैर्यविद्याभयायुरारोग्यैश्वर्याभिवृद्ध्यर्थं व्यापाराभिवृद्ध्यर्थं धनकनक वस्तुवाहनाभिवृद्ध्यर्थं मनोवाञ्छाभिवृद्ध्यर्थं श्रीलक्ष्मी गणपति आदित्यादि नवग्रह रुद्रदेवता सकलदेवता मूलमन्त्रहोमं करिष्ये।